द्विशतं संजाता 800 व्रणितानां चिकित्सालयेषु उपचारः प्रचलति। प्रधानमंत्री दुर्घटनास्थलं प्राप्तवान्, स्थितिं च समीक्षितवान्, चिकित्सालयेषु उपचर्यमाणैः जनैः समं मिलितवान्। दुर्घटनानन्तरम् अवरुद्धस्य रेलमार्गस्य पुनः सेवायै युद्धस्तरे कार्यं प्रवर्तमानम्। मृतकानां व्रणितानां च यात्रिणां परिजनाः विशेष रेलयानैः गृहं प्रति प्रेष्यन्ते। राष्ट्रपति पदासीना द्रौपदी मुर्मू वर्या गतरात्रौ प्रथमं तावत् सूरीनाम देशस्य राजकीय यात्रायै प्रस्थिता। सूरीनामे भारतीयानाम् आगमनस्य सार्धैकशततमीं वर्षपूर्तिं स्मृतिम् आलक्ष्य आयोक्ष्यमाणे समारोहे मुख्य अतिथित्वेन उपस्थास्यति। यात्रायाः द्वितीये चरणे सर्बिया देशं गमिष्यति। केन्द्रीय गृहमन्त्रिणा अमित शाहस्य अद्य केरल यात्रा। कोच्चि स्थितस्य अमृता चिकित्सालयस्य रजत जयन्ती समारोहे भविष्यति सम्मिलितः। अमेरिकीयः रक्षामन्त्री लॉयड ऑस्टिन अद्य द्विदिवसीय यात्राम् उद्दिश्य भारतम् आयाति। अमेरिकीय रक्षामन्त्रिणः एषा द्वितीया भारतयात्रा अस्ति। रक्षामन्त्रिणा राजनाथ सिंहेन समं श्वः द्विपक्षीयां वार्तां करिष्यति। इंग्लिश क्लब मैनचेस्टर सिटी इत्यनेन दलेन पादकन्दुक चषक स्पर्धायाः निर्णायके द्वन्द्वे मैनचेस्टर यूनाइटेड इत्येतत् दलं पराजितम्। गुण्डोगन इत्येषः क्रीडारम्भे एव गोलकं समर्ज्य कीर्तिस्तम्भं रचितवान्। अपि च उत्तरप्रदेशे आयोजितस्य खेलो इंडिया यूनिवर्सिटी गेम्स इत्येतस्य समापनं सञ्जातम्। बालासोरे दुर्घटनायां मृतकानां प्रति संवेदनया सममेव समापन समारोहः साधारणतया सम्पन्नः। अभिवादये, अहमस्मि हेमलता। अत्र भवतां भवतीनां च स्वागतं डीडी न्यूज़ वार्ता प्रसारणे अस्मिन्। अथ वार्ताः विस्तरेण। राष्ट्रपति पदासीना द्रौपदी मुर्मू वर्या गतरात्रौ प्रथमं तावत् सूरीनाम देशस्य राजकीय यात्रायै प्रस्थिता। राष्ट्रपति वर्या अद्य आरभ्य अस्य मासस्य 9 दिनाङ्कं यावत् सूरीनाम सर्बिया देशयोः यात्रायां भविष्यति। स्वीय यात्रायाः प्रथमे चरणे राष्ट्रपति वर्या सूरीनामस्य राष्ट्रपतेः चन्द्रिका प्रसाद संतोखी इत्यस्य निमन्त्रणं स्वीकृत्य जून मासस्य 6 दिनाङ्कं यावत् सूरीनाम देशे प्रवासं करिष्यति। सूरीनामे भारतीयानाम् आगमनस्य सार्धैकशततमीं वर्षपूर्तिं स्मृतिम् आलक्ष्य तत्र जून मासस्य 5 दिनाङ्के आयोक्ष्यमाणे समारोहे राष्ट्रपति वर्या मुख्यमंत्री अतिथित्वेन उपस्थास्यति। सममेव तत्रत्येन राष्ट्रपतिना समं द्विपक्षीयां वार्तां करिष्यति। अत्रान्तरे राष्ट्रपति वर्या तत्रत्येन भारतीय समुदायेन समं संवादं समाचरिष्यति। राष्ट्रपतेः एषा यात्रा न केवलम् उभयोः देशयोः मध्ये सद्भावनां प्रदर्शयति, प्रत्युत वैश्विक मञ्चे भारतस्य वर्धमानां स्थितिम् अपि सन्दर्शयति। ततः परं यात्रायाः द्वितीये चरणे राष्ट्रपति वर्या सर्बिया यात्रायै प्रस्थास्यति। तत्रत्येन स्वीय समकक्षेण समं द्विपक्षीयां मन्त्रणां कृत्वा पारस्परिक हित प्रकरणेषु विचारं करिष्यति। एकस्मिन् व्यापारिक कार्यक्रमे राष्ट्रपति वर्या तत्र भारतीय समुदायम् अपि संबोधयिष्यति। विदेश मंत्री डॉक्टर एस जयशंकरः दक्षिण अफ्रीका नामीबिया देशयोः आधिकारिक यात्रायाम् अस्ति। यात्रावधौ विदेशमंत्री दक्षिण अफ्रीकायाः राष्ट्रपतिना समं मेलनं समाचरितवान्। अथ उक्तवान् यत्
राष्ट्रपतिना समं सम्मिल्य प्रसन्नः अस्मि। विदेशमन्त्री तत्र अन्यैः ब्रिक्स मन्त्रिभिः समं सम्मिल्य प्रधानमन्त्रिणः नरेन्द्रमोदिनः व्यक्तिगताभिवादनेन तान् अवगतं कृतवान्। ब्रिक्स समूहस्य समुन्नत्यर्थं तदीय मार्गदर्शनाय विचाराय च महत्त्वं प्रदत्तं। विदेशमन्त्रिणा यात्रायाः प्रथमे चरणे डॉक्टर जयशंकरः दक्षिणाफ्रीकायाः केपटाउन नगरे ब्रिक्स विदेशमन्त्रिणां सम्मेलने सहभागं कृतवान्। विदेशमन्त्री डॉक्टर एस जयशंकरः केपटाउन नगरे भारतीय प्रवासिभिः समं संवादं साधितवान्। तेन कथितं यत् दक्षिणाफ्रीका देशे भारतीय समुदायेन समं संवादं कृत्वा मोदते मनः। भारत दक्षिणाफ्रीका देशयोः सम्बन्धानां 30 वर्षपूर्ति विषये भारतीयानाम् उल्लेखनीयं योगदानम् अपि प्रशंसितं विदेशमन्त्रिणा। ओडिशायां शुक्रवासरे सायं भीषण रेल दुर्घटना दुरापादिता, यत्र मृतकानां संख्या समेध्य 80,200 संजाता। 800 व्रणितानां जनानां चिकित्सालयेषु उपचारः प्रचलति। प्रशासनस्य प्राथमिकता व्रणितानाम् उपचारे अस्ति। शनिवासरे प्रधानमन्त्री दुर्घटनास्थलं प्राप्तवान्, स्थितिं च समीक्षितवान्। चिकित्सालयेषु उपचर्यमाणैः जनैः समं मिलितवान्। दुर्घटनास्थले प्रवर्तमानं कार्यमपि प्रधानमन्त्री निरीक्षितवान्। राष्ट्रियापत्मोचन बलस्य कर्मिभिः समं संवादं साधितवान्। आपदा प्रबन्धने लग्नैः कर्मिभिः, स्थानीयाधिकारिभिः अथ रेलभागेन सम्बद्धैः जनैः विस्तृतां सूचनां प्राप्तवान्। दुर्घटनायां मृतकान् प्रति प्रधानमन्त्री संवेदनां व्यक्तवान्। सः उक्तवान् यत् अहम् अत्यन्तं दुःखितः अस्मि। वेदनाः प्रकटयितुं शब्दाः न सन्ति। अत्रान्तरे प्रधानमन्त्री ओडिशायाः रेल दुर्घटनानन्तरं जगतः नेतॄणां शोकसन्देशाय आभारं प्रकटितवान्। तेन कथितं यत् तेषां सन्देशाः शोकसन्तप्त परिवारेभ्यः दुःखसहन शक्तिं प्रदद्युः। केन्द्रीय स्वास्थ्य मंत्री डॉक्टर मनसुख मांडविया अद्य प्रातः भुवनेश्वरं गमिष्यति। स्वास्थ्य मंत्री अखिल भारतीय आयुर्विज्ञान संस्थान एम्स इत्यत्र भुवनेश्वरं समेत्य कटक आयुर्विज्ञान महाविद्यालयस्य निरीक्षणम् अपि करिष्यति। स्वास्थ्य मंत्री रेल दुर्घटनायां व्रणितानां जनानां चिकित्सा कार्यं सुनिश्चेतुं समीक्षां करिष्यति। सममेव दिल्ली अखिल भारतीय आयुर्विज्ञान संस्थान एम्स इत्यत्र समेत्य भिन्न चिकित्सालयात् 16 सदस्यीय चिकित्सकानां समूहः अपि गमिष्यति। सूचना अस्ति यत् अधुना अपि 60,100 मृतकानाम् अभिज्ञानम् अधुना अपि न अभवत्। केचन व्रणिताः भुवनेश्वर अखिल भारतीय आयुर्विज्ञान संस्थान एम्स इत्यत्र चिकित्सायै प्रेषिताः भविष्यन्ति। तेषां शवलेपनं भविष्यति, येन तेषां परिजनाः अभिज्ञानं कर्तुं शक्ष्यन्ति। ओडिशायां भयावह रेल दुर्घटनायाः परं प्रत्येकस्तरे समाश्वासनं प्रदातुं कार्यं युद्धस्तरे क्रियते। क्षतिग्रस्तानां रेलयानानाम् अन्ये यात्रिणः तेषां गृहं प्रति प्रेषणस्य कार्यं प्रचलति। दुर्घटनायाः कारणात् नैकाः रेलमार्गाः प्रभाविताः अभवन्। रेलयानस्य परिचालनं सुनिश्चेतुं रेलपट्टिकाः कर्तयित्वा समीचीनं क्रियते, येन शीघ्रातिशीघ्रं रेलयानानां परिचालनम् आरम्भयितुं शक्यते। पट्टिकाः सुष्ठुः कर्तुं 1,000-दपि अधिकाः श्रमिकाः आदिनं कार्येषु संलग्नाः सन्ति। देखिए, अभी यहाँ पे 7 पोकलिन काम कर रही है। करीब 1000 के आसपास लेबर्स हैं जो काम कर रहे हैं। और इसके अलावा रोड क्रेन्स भी आ रही है, जो 50 टन, 400 टन और 160 टन की क्रेन्स भी अवेलेबल है। वो भी साइड पे काम कर रही है और करने वाली और क्रेन्स आ रही है। तो ये अभी रेस्टोरेशन का काम चालू है। नाइट में लाइटिंग का प्रॉपर अरेंजमेंट किया हुआ है, ज़्यादा कोई डिफिकल्टीज नहीं है। दो ART की पूरी इक्विपमेंट्स लगी हुई है और भी दूसरे ART का भी इक्विपमेंट यहाँ पे लाके इंस्टॉल किया हुआ है, वो काम चल रहा है। प्राइमरी
इंक्वायरी जो होती है वो बहुत ही रफ इंक्वायरी होती है। जो डिटेल इंक्वायरी होती है वो सीआरएस देते हैं, जो कि सारे एस्पेक्ट्स को काफ़ी डिटेल में स्टडी करते हैं, सारा पैरामीटर्स और करेक्ट एनालिसिस सारे पैरामीटर्स को रीड करते हैं, मतलब सारा डिटेल सीआरएस ही दे पाते हैं। जो इनिशियल जो होता है वो बहुत ही रफ एस्टिमेट होता है जो कि सुपरवाइजर लेवल करते हैं, उसमें सिग्नल का है, लेकिन वो चेंज हो सकता है, डेट इज नॉट फाइनल। केन्द्रीय गृहमन्त्रिणः अमित शाहस्य अद्य केरलयात्रा प्रारप्स्यते। सः तत्र कोच्चि स्थितस्य अमृता चिकित्सालयस्य रजतजयन्ती समारोहे भविष्यति सम्मिलितः। अयं चिकित्सालयः आधुनिकसुविधा संवलितः अस्ति। सूचना प्रकाशन रेल मण्डलस्य दिल्ल्याः कार्यकारी निदेशकः अमिताभ शर्मा भारतीय रेल भागस्य सुरक्षा कवच प्रणाली संवादं कुर्वन् उक्तवान् यत् एंटी कॉलिजन इति उपकरणम् एका पुरातनी प्रविध्यगता पद्धतिः अस्ति। कवच प्रणाली तावत् तस्य एकाम् उन्नतरूपम् अस्ति, या हि खलु 14-2000 वर्षस्य अनन्तरं स्वदेशे विकसितम् अस्ति। सममेव तेन कथितं यत् दक्षिण-मध्य रेलभागः एतां सुरक्षा प्रणालीं बृहत्तम स्तरे विकसति। हैदराबाद नगरं G20 स्वास्थ्य कार्यकारी समूहोपवेशनस्य तृतीय मन्त्रणायाः अध्यक्षतां कर्तुं सज्जमस्ति। केन्द्रीय स्वास्थ्य मंत्री डॉक्टर मनसुख मंडावियाः अद्य उपवेशनस्य उद्घाटनसत्रे सहभागितां करिष्यति। अथ भारतस्य स्वास्थ्यक्षेत्रे उपलब्धीनां आधारिता एकां प्रदर्शनीम् अपि उद्घाटयिष्यति। प्रधानमंत्री नरेंद्र मोदिनः वाशिंगटन यात्रायाः पूर्वं संयुक्तराज्यामेरिकायाः रक्षामन्त्री लॉयड ऑस्टिनः अद्य आरभ्य द्विदिवसीय यात्रायाम् अस्ति। अस्मिन् क्रमे सः द्विपक्षीय रणनीतिक सम्बन्धान् वर्धयितुं चर्चां करिष्यति। लॉयड ऑस्टिनः रक्षामन्त्री राजनाथ सिंहं मेलिष्यति। ऑस्टिनः जापान, सिंगापुर, फ्रांस, भारत देशानां यात्रायाः उद्घोषणा कुर्वन् प्रावोचत् यत् सः राजनाथ सिंहं समेत्य अन्यैः नेतृभिः सह मेलितुं भारतयात्रां करिष्यति। 21-20 जनवरी मासे पदभारं निभालनात् परम् ऑस्टिन इत्यस्य द्वितीयवारम् एषा भारतयात्रा भविष्यति। सममेव ऑस्टिनः अस्मिन् वर्षे भारतयात्रायां चतुर्थः अमेरिकीयः मन्त्रिमण्डलस्तरस्य सचिवः भविष्यति। इतः पूर्वं विदेशमन्त्री एंटनी ब्लिंकनः, वित्तमन्त्री जेनेट येलेनः, वाणिज्यमन्त्री जीना रायमोण्डो फरवरी-मार्च मासयोः भारतस्य यात्राम् अकुर्वन्। उत्तरप्रदेशे आयोजितस्य खेलो इंडिया यूनिवर्सिटी गेम्स इत्येतस्य तृतीय संस्करणस्य समापनं गतदिने वाराणसी स्थितस्य IIT बनारस हिंदू विश्वविद्यालयस्य टेक्नो स्टेडियम पवेलियन इति प्रांगणे अभवत्। बालासोरे रेल दुर्घटनायां मृतकान् प्रति संवेदनया सममेव समापन समारोहः साधारणतया सम्पन्नः। पंजाब विश्वविद्यालयस्य क्रीडकाः भव्यं प्रदर्शनं कृतवन्तः। 26 स्वर्णपदकैः 17 रजतपदकैः 26 कांस्यपदकैः च समम् अभियाने प्रथमं स्थानं प्राप्तम्। प्रिय दर्शकाः, वार्तावली कार्यक्रमस्य प्रसारणं सद्यः एव अर्थात् प्रातः 7:30 करिष्यते। कार्यक्रमस्य पुनः प्रसारणं च अद्यैव प्रातः 11:30 भविष्यति। हित्वा सुखी भवे। विनायकं नमस्कुर्मो धीरं दामोदरं स्तुमः सा वरकरं बिभ्राणा प्रीता भवतु भारती। इतः एव समारब्धा नव संसद भवनस्य निर्माणार्थं क्रियान्वयनपरा कल्पना। अगर डॉक्टर अंबेडकर का बस चलता या संविधान सभा उनकी बात मान लेती तो संस्कृत भारत की राष्ट्रभाषा होती। नफरत करने वालों के सीने में प्यार भर दूं, अरे मैं वो परवाना हूँ पत्थर को मोम कर दूं। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनव वार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।